वर्ण पाद्मानेत्र सुवास्य वदन का कोपि समारा दण्डकमण्डन्याङ्गराशक जैकुण्डरैष जैलोग्य श्वरा कवचर कलियुगे श्री स्वामी शरद अवतारक ब्रह्माणंद परम सुखदे पदारोती लेता त्वमसा जिलाषम् एकां निजं विमलमचरम् सर्वज साशि भूता भावालीता त्रिगुणरहिता सद्गुरु तं नमामि गुरु ब्रह्म तस्म श्री गुरव माध्यव स्व स्वाहां वोक्ष वक्ष आज स्वर्ण आहाराज ये प्रतिष्ठा आजम पवित्रम परम स्ना श्री ना गुरु स्वामी समर्थमाराजे वताभ्यो नमः घृतस्नानं समर्पयामि घृतस्नानान्तरेण शुद्धो धृतस्नानं समर्पयामि सकालपूजात् सर्वोपचाराय पुष्पं समर्पयामि दशोपचाराय प्रार्थना पूर्वाक् नमस्कारं करोमि ओ

स्वामी समर्थ मारा देवता व्यो नमः मन्त्रपुष्पाञ्जलि समर्पयामि